श्रीनरसिंहगिरि अष्टोत्तरशतनाम स्तोत्रम्। ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेशवरप्रेष्ठो मण्डलेशवरप्रदः मण्डलेश गुरुश्रेष्ठो मण्डलेशवरस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्टविनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषायपरिवेष्टितः ज्ञानमुद्रादक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः बीकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथ लिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादिचित्रयज्ञप्रवर्तकः लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धापरं प्रकाशानन्तपूजितः जुनापीठस्थरामेशवरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृतः निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दनगिरिब्रह्म सन्न्यासाश्रमदीक्षितः
मण्डलेश कुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानस्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्ट भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेश वरप्रेष्ठो मण्डलेश वरप्रदः मण्डलेश गुरुश्रेष्ठो मण्डलेश वरस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्ट विनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषाय परिवेष्टितः ज्ञानमुद्रादक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः बीकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः
गणेश जय यात्रादि प्रतिष्ठापन तत्परः गणेश शक्ति सुरेश विष्णु भक्ति प्रचारकः सर्ववर्ण समानमन्नाथ लिंग पूजा प्रवर्धकः गीतोत्सव सपर्यादि चित्रयज्ञ प्रवर्तकः लोकेश्वरानंद प्रियो दयानंद प्रसेवितः आत्मानंद गिरिज्ञान सतीर्थ परिवेष्टितः अनंत श्रद्धा परम प्रकाशानंत पूजितः जुनापीठस्थ रामेश वरानंद गिरे गुरु माधवानंद संवेष्टा काशिकानंद देशिकः वेदांत मूर्तिराचार्यो शान्तोदन्तः प्रभु सुहृता निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दन गिरिब्रह्म सन्न्यासाश्रमदीक्षितः मण्डलेश कुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानंद गिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीय पददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानन् स्नानपूजा जपध्यान प्रचोदकः तुरीयाश्रम संविष्ट भाष्यपाठ प्रवर्तकः अष्टलक्षी प्रदस्तृप्तः स्पर्शदीक्षा विधायकः अहौतुक कृपा सिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवास प्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंह ब्रह्म वेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धा भक्ति समन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेश वरप्रेष्ठो मण्डलेश वरप्रदः मण्डलेश गुरुश्रेष्ठो मण्डलेश वरस्तुतः निरञ्जन प्रपीठस्थो निरञ्जन विचारकः निरञ्जन सदाचारो निरञ्जन तनुस्थितः वेद विद्वेद हृदयो वेदपाठ प्रवर्तकः वेदराध्यानन्त संविष्टो वेदपथ प्रखण्डकः शाङ्कराद्वैत व्याख्याता शाङ्कराद्वैत संस्थितः शाकराद्वैत विद्वेष्ट विनाशनपरायणः अत्याश्रमाचाररतो भूतिधारण तत्परः सिद्धासन समासीनो काञ्चनाभो मनोहरः
अक्षमालाधृतग्रीवः काषाय परिवेष्टितः ज्ञानमुद्रा दक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः विकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथ लिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादिचित्रयज्ञप्रवर्तकः लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धापरं प्रकाशानन्तपूजितः जुनापीठस्थरामेश वरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृतः निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दनगिरिब्रह्म सन्न्यासाश्रमदीक्षितः मण्डलेशकुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानस्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्ट भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादिसमस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः
नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेशवरप्रेष्ठो मण्डलेशवरप्रदः मण्डलेशगुरुश्रेष्ठो मण्डलेशवरस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्टविनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषाय परिवेष्टितः ज्ञानमुद्रा दक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः बीकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथलिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादिचित्रयज्ञप्रवर्तकः लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धापरं प्रकाशानन्तपूजितः जुनापीठस्थरामेशवरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृतः निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंसपरम्परा जनार्दनगिरिब्रह्म सन्न्यासाश्रमदीक्षितः मण्डलेशकुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः
उषोत्थानं स्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्टः भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेशवरप्रेष्ठो मण्डलेशवरप्रदः मण्डलेशगुरुश्रेष्ठो मण्डलेशवरस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्टविनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषायपरिवेष्टितः ज्ञानमुद्रादक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः बीकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथ लिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादि चित्रयज्ञप्रवर्तकः
लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धा परं प्रकाशानन्तपूजितः जुनापीठस्थरामेशवरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृता निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दनगिरिब्रह्म्य सन्न्यासाश्रमदीक्षितः मण्डलेशकुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानस्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्ट भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेशवरप्रेष्ठो मण्डलेशवरप्रदः मण्डलेशगुरुश्रेष्ठो मण्डलेशवरस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्ट विनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषाय परिवेष्टितः ज्ञानमुद्रादक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः
मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः विकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथ लिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादिचित्रयज्ञप्रवर्तकः लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धापरं प्रकाशानन्तपूजितः जुनापीठस्थरामेशवरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृता निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दनगिरिब्रह्म सन्न्यासाश्रमदीक्षितः मण्डलेशकुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानस्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्टः भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः ब्रह्मवर्णसमुद्भूतो ब्रह्ममार्गप्रवर्धकः ब्रह्मज्ञानसदासक्तो ब्रह्मज्ञानपरायणः शिवपञ्चाक्षररतो शिवज्ञानविनाशकः शिवाभिषेकनिरतः शिवपूजापरायणः नारायणप्रवचनो नारायणपरायणः नारायणप्रत्नतनु नारायणनयस्थितः दक्षिणामूर्तिपीठस्थो दक्षिणामूर्तिदेवतः श्रीमेधा दक्षिणामूर्ति मन्त्रयन्त्रसदारतः मण्डलेशवरप्रेष्ठो मण्डलेशवरप्रदः
मण्डलेश गुरुश्रेष्ठो मण्डलेश वस्तुतः निरञ्जनप्रपीठस्थो निरञ्जनविचारकः निरञ्जनसदाचारो निरञ्जनतनुस्थितः वेदविद्वेदहृदयो वेदपाठप्रवर्तकः वेदराध्यानन्तसंविष्टो वेदपथप्रखण्डकः शाङ्कराद्वैतव्याख्याता शाङ्कराद्वैतसंस्थितः शाकराद्वैतविद्वेष्ट विनाशनपरायणः अत्याश्रमाचाररतो भूतिधारणतत्परः सिद्धासनसमासीनो काञ्चनाभो मनोहरः अक्षमालाधृतग्रीवः काषाय परिवेष्टितः ज्ञानमुद्रादक्षहस्तो वामहस्तकमण्डलुः सन्न्यासाश्रमनिर्भाता परहंसधुरन्धरः सन्न्यासी नैसंस्कर्ता परहंसप्रमाणकः माधुर्यपूर्णचरितो मधुराकारविग्रहः मधुवाङ्गनिग्रहरतो मधुविद्याप्रदायकः मधुरालापचतुरो निग्रहानुग्रहक्षमः आर्धरात्रध्यानरतः स्त्रीपुण्ड्राङ्कितमस्तकः आरण्यवार्तिकपरः पुष्पमालाविभूषितः वेदान्तवार्तानिरतः प्रस्थानत्रयभूषणः सानन्दज्ञानभाष्यादिग्रन्थग्रन्थिप्रभेदकः दृष्टानन्तानुक्तिकुशलो दृष्टानन्तार्थनिरूपकः बीकानेरगुरुवाग्मी वाङ्गदेशप्रपूजितः लाहौरसरगोदादौ हिन्दुधर्मप्रचारकः गणेशजययात्रादिप्रतिष्ठापनतत्परः गणेशशक्तिसुरेश विष्णुभक्तिप्रचारकः सर्ववर्णसमानमन्नाथ लिङ्गपूजाप्रवर्धकः गीतोत्सवसपर्यादिचित्रयज्ञप्रवर्तकः लोकेश्वरानन्दप्रियो दयानन्दप्रसेवितः आत्मानन्दगिरिज्ञानसतीर्थपरिवेष्टितः अनन्तश्रद्धापरं प्रकाशानन्तपूजितः जुनापीठस्थरामेश वरानन्दगिरे गुरुः माधवानन्दसंवेष्टा काशिकानन्ददेशिकः वेदान्तमूर्तिराचार्यो शान्तोदन्तः प्रभुसुहृतः निर्ममो विश्वतरणिः स्मितास्यो निर्मलो महान् तत्त्वमस्यादिवाक्योऽथ दिव्यज्ञानप्रदायकः गिरीशानन्दसम्प्राप्त परमहंस परम्परा जनार्दनगिरिब्रह्म सन्न्यासाश्रमदीक्षितः मण्डलेशकुलश्रेष्ठ जयेन्द्रपुरी संस्तुतः रामानन्दगिरिस्थान स्थापितो मण्डलेश्वरः सन्दमहेशानन्दाय स्वकीयपददायकः यतीन्द्रकृष्णानन्दैश्च पूजितपादपद्मकः उषोत्थानस्नानपूजा जपध्यानप्रचोदकः तुरीयाश्रमसंविष्टः भाष्यपाठप्रवर्तकः अष्टलक्षिप्रदस्तृप्तः स्पर्शदीक्षाविधायकः अहौतुककृपासिन्धुर्नघो भक्तवत्सलः विकारशून्यो दुर्धर्षः शिवशक्तो वरप्रदः
काशीवासप्रियो मुक्तो भक्तमुक्तिविधायकः श्रीभट्टपरमहंसादि समस्तविरुदाङ्कितः नरसिंहब्रह्मवेदान्त जगत्यध जगद्गुरुः विलयं यान्ति पापानि गुरुनामानुकीर्तनात् मुच्यते नात्र सन्देहः श्रद्धाभक्तिसमन्वितः। इति श्री नरसिंहगिरि अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।